तृतीयदशकः महाकाली अवतारः। ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तुते। जगत्सु सर्वेषु पुरा विलीनेषु एकार्णवेशे शतनौ प्रसुप्ते हरौ सुरारी मधुकैटभाग्यौ महाबलावप्सु विजह्रतुर्द्वौ समासहस्रं यतचित्तवृत्ति वाग्बीजमन्त्रं वरदे जपन्तौ प्रसादिताया असुरौ भवत्याः स्वच्छन्दमृत्युत्वमवापतुस्त्वौ एकाम्बुधौ तौ तरलोर्मिमाले निमज्जनोन्मज्जनके लिलोलौ यदृच्छया वीक्षितमब्जयोनिं रणोत्सुकावो चतुरिद्धगर्वौ पद्मासनं वीरवरोपभोग्यं न भीरुभोग्यं न वराकभोग्यं मुञ्चेदमद्यैव न यासि चेत्त्वं प्रदर्शयस्वं युधि शौर्यवत्वम् इदं समाकर्ण्य भयाद्विरिञ्चः सुषुप्तिनिष्पन्दममोघशक्तिं प्रबोधनार्थं हरिमिद्धभक्त्या तुष्टावनैवाचलदम्बुजाक्षः अस्पन्दतात्वस्य कयापि शक्त्या कृतेति मत्वा मतिमान् विरिञ्चः प्रबोधयैनं हरिमेव मुक्त्वा स्तोत्रैर्विचित्रैर्भवति मनौषीत् नुतिप्रसन्नाब्जभवस्य तूर्णं निःसृत्य विष्णो सकलाङ्गतस्त्वं दिवि स्थिता तत्क्षणमेव देवो निद्राविमुक्तो हरिरुत्थितोऽभूत् अथैष भीतं मधुकैटभाभ्यां विरिञ्चमालोक्य हरिर्जगाद अलम्भयेनाहमिमौ सुरारी हन्तास्मि शीघ्रं समरेऽत्र पश्य एवं हरौ वक्तरि तत्र दैत्यौ रणोत्सुकौ प्रापतुरिद्धगर्वौ तयोरविज्ञाय बलं मुरारिः युद्धोद्यतो भूदजरक्षणार्थम् बिभेमिरागादिमहारिपुभ्यो जेतुं यतिष्येऽहमिमां सुशक्तान् तदर्थशक्तिं मम देहि नित्यं निद्रालसो मा च भवानि मातः। काळि काळि महाकाळि भद्रकाळि नमोऽस्तु ते कुलं च कुलधर्मं च मां च पालय पालय। ॐ श्रीमात्रे नमः।